सुप्रभातं, नमस्काराः। गतदिनस्य अवशिष्ट अंशम् अद्य वयं समापयामः। गतकक्षायां भवन्तः एतावत् ज्ञातवन्तः यथा अस्मिन् भागे किमुक्तमासीत्। अत्र मीमांसाशास्त्रानुसारम् इति सूचितमासीत् यत् गौरनुबन्ध्यः इत्यादौ यथा गोत्वजात्या व्यक्तिराक्षिप्यते तत्र हेतुः लक्षणा इति। लक्षणाशब्दशक्त्या एवं बोधो जायते इति। किमर्थं तर्हि सूचितं विशेष्यं नाभिधा गच्छेत् क्षीणशक्तिर्विशेषणे इति न्यायात्। पुनश्च एवमपि सूचितं यत् तत्र अन्वयः न भवति, यतोहि गोत्वजातेः आलम्बनं हननं कर्तुं न शक्नुमः, अतः तत्र लक्षणायाः क्षेत्रम् इति। किन्तु आचार्येण एतदुक्त्वा खण्डनं कृतं। किं तेन उक्तं? न तु अत्र रूढिः वर्तते न वा प्रयोजनं वर्तते, तर्हि अत्र उपादानलक्षणा न उदाहर्तव्या, एतत् उपादानलक्षणायाः उदाहरणं न भवति इति। पुनरपि प्रश्नः भवति, तर्हि अत्र जात्या व्यक्तिः कथम् आक्षिप्यते? तेन उत्तरं प्रदत्तम् अविनाभावित्वात्। तत्र द्वयोर्मध्ये कः सम्बन्धः भवति? अविनाभावः। यतोहि व्यक्तिं विना जातिः भवितुं न शक्यते। मनुष्यत्वं मनुष्ये एव आश्रितं भवति, पशुत्वं तत्र पशुषु एव आश्रितं भवति, तथैव गोत्वं गवि एव भवति। अतः अत्र एवं ईदृशी शङ्का न भवेत्, एतत् आचार्येण सूचितं। ततः तेन स्वस्य कतिचन उदाहरणानि अपि प्रदत्तानि, यथा क्रियताम् इत्यत्र कर्ता। एवं कोऽपि कथयति क्रियतां, तर्हि कर्तृपदस्य वयम् अनुमानं कुर्मः। कुरु इति कथयति चेत् कर्मणः अनुमानं जायते। प्रविश इति कश्चित् कथयति चेत् तत्र किमपि स्थलं वर्तते इति अनुमानं वयं कुर्मः। किमपि खाद्यपदार्थं कोऽपि दर्शयित्वा तस्य नामोच्चारणं करोति चेत् तत्र भक्षय इति क्रियापदं वर्तते, एतत् वयम् अनुमानं कुर्मः। तर्हि एतावत् भवद्भिः ज्ञातं। सम्प्रति आचार्य मम्मटः मीमांसाशास्त्रस्यैव अपरं प्रसिद्धम् उदाहरणं प्रस्तौति। पीनो देवदत्तो दिवा न भुङ्क्ते। पीनः नाम स्थूलः। कश्चित् देवदत्तः वर्तते, स्थूलः दृश्यते, तो कोई यह बात कह रहा है कि ये जो स्थूल देवदत्त है यह दिन में नहीं खाता, तो हमें तत्काल एक बोध होता है कि स्थूलता तो दिखाई दे रही है और यह दिन में नहीं खाता है, अर्थात यह रात में खाता है। तो जो मीमांसक है वे स्वयं इस बात को कहते हैं क्या इत्यत्र रात्रि भोजनं न लक्ष्यते, अर्थात यत् रात्रि भोजनं सः करोति, रात्रौ सः भुङ्क्ते, एतस्य बोधः लक्षणया न जायते इति ते स्वयं कथयन्ति मीमांसकाः। तर्हि अत्र बोधः कथं जायते? ते कथयन्ति अर्थापत्या अत्र ज्ञानं भवति। इदानीं भवत्सु बहूनाम् एतद् ज्ञानं न स्यात्। अर्थापत्तिः का? तत्र एषः नूतनः शब्दः, पारिभाषिकशब्दः। अर्थापत्तिप्रमाणं भवति। यथा प्रत्यक्षप्रमाणम्, अनुमानप्रमाणम्, उपमानप्रमाणं, तथैव अर्थापत्तिप्रमाणम्। अस्य भेदद्वयम्, श्रुतार्थापत्तिः, दृष्टार्थापत्तिः। कुत्र भवति? यत्र अनुपपद्यमानः शब्दः शब्दान्तरं कल्पयति सा श्रुतार्थापत्तिः। इयमेव शब्द अध्याहारः इति उच्यते। यथा द्वारम् इति शब्दः
पिधेहि इति क्रियापदम्। यत्र च दृष्टः श्रुतः वा अर्थो अनुपपन्नो अर्थान्तरं कल्पयति सा अर्थापत्तिः। इयमेव अर्था अध्याहार इत्युच्यते। तर्हि अर्थापत्तेः भेदद्वयं सूचितं। सामान्यतया यत्र अनुपपद्यमान अर्थं स्वयं दृष्ट्वा उपपादक अर्थस्य कल्पना क्रियते, यथा देवदत्तः स्थूलः देवदत्तः पुरतः अस्ति, वयं स्वयं पश्यामः देवदत्तं, पुनः कल्पनां कुर्मः एषः स्थूलः अस्ति, दिवसे भोजनं न करोति, तर्हि एषः रात्रौ भोजनं करोति। तर्हि अत्र किं वयं स्वयं दृष्टवन्तः, अतः दृष्टार्थापत्तिः। हमने खुद देवदत्त को देखा और ये अनुमान किया, कल्पना की, तो ये दृष्टार्थापत्ति का उदाहरण हुआ। किंतु अन्येन अनुपपद्यमानार्थं श्रुत्वा, किसी और के माध्यम से हमने ऐसा एक अर्थ सुना जो कि अनुपपद्यमान है, वहाँ जो है हमें किसी अन्य अर्थ का कल्पना करनी होगी, किसी अन्य अर्थ की कल्पना हम करते हैं। तो अनुपपद्यमान अर्थ को सुनकर उपपादक अर्थ की कल्पना करते हैं, तत्र तु श्रुतार्थापत्तिः यतोहि अन्येन उक्तम् अस्माभिः श्रुतम् इति। रात्रिभोजनस्य ज्ञानं रात्रो भुङ्क्ते अनेन शब्दा अध्याहारेण भवति। पीनो देवदत्तो दिवा न भुङ्क्ते, अत्र द्वयोः उदाहरणं भवति। अर्थात् अत्र श्रुतार्थापत्तिः अपि भवितुं शक्यते, दृष्टार्थापत्तिरपि भवितुं शक्यते। रात्रिभोजनस्य ज्ञानं यदा भवति, रात्रौ भुङ्क्ते, अनेन शब्देन वयं शब्द अध्याहारेण अत्र बोधं कर्तुं शक्नुमः। अर्थार्थापत्तिपक्षे शब्द अध्याहारम् अकृत्वा रात्रिभोजनरूप अर्थस्य अध्याहारः क्रियते। तर्हि आचार्येण मम्मटेन कथ्यते यत् रूढिप्रयोजनान्यतरस्मिन् असत्यपि केवलं मुख्यार्थबाधादेव लक्षणा स्यात्, तर्हि अत्रापि लक्षणा भवेत्। पीनोऽयं देवदत्तः दिवा न भुङ्क्ते अस्मिन् वाक्ये अपि। किमर्थम्? अत्रापि मुख्यार्थः बाधितः एव। कथं? दिवा भोजनाभावविशिष्टस्य पीनत्वरूपमुख्यार्थः अत्र अन्वयो न जायते। अत्र मुख्यार्थबाधः दृश्यते न वा? देवदत्त स्थूल है लेकिन वो दिन में नहीं खाता, तो यहाँ पर मुख्यार्थ में बाधा उत्पन्न हो रही है या नहीं? कोई सोच सकता है ना, जब खाता नहीं तो मोटा कैसे है? इसीलिए कहा दिवा भोजनाभाव विशिष्टस्य पीनत्व रूप मुख्यार्थः अत्र बाधितः जायते, तस्य अन्वयः न भवति चेत् रात्रि भोजन रूप अर्थे लक्षणा स्वीकरणीया। किंतु मीमांसकाः तत्र लक्षणां न स्वीकुर्वन्ति। अतः आचार्यः कथयति मम्मटः यत् यथा पीनोऽयं देवदत्तः दिवा न भुङ्क्ते इत्यत्र भवन्तः लक्षणां न अङ्गीकुर्वन्ति, तथैव गौरनुबन्ध्यः इत्यत्रापि लक्षणा नैव स्वीकर्तव्या। अनेन उदाहरणेन आचार्यः स्वस्य मतम् इतोपि दृढीकरोति। पुनः मुकुलभट्टेन उपादानलक्षणायाः एतदेव उदाहरणं स्वग्रन्थे प्रदत्तम्, तस्यापि खण्डनं जायते। अर्थात् अत्र मम्मटेन एतत् सूचयित्वा एतदपि उक्तं यत् मीमांसकाः स्वयं कथयन्ति पीनो देवदत्तो दिवा न भुङ्क्ते, एतत् अर्थापत्तेः उदाहरणं। ये अर्थापत्ति प्रमाण के उदाहरण में मीमांसा शास्त्र में प्रस्तुत किया जाता है यह वाक्य, और वहाँ विशेष रूप से यह कहा गया है कि यह जो उदाहरण है यह अर्थापत्ति का उदाहरण है, यहाँ पे लक्षणा शब्द शक्ति नहीं मानी जानी चाहिए। और जो मुकुल भट्ट हुए हैं उन्होंने अपने ग्रंथ में इसे लक्षणा के उदाहरण के रूप में प्रस्तुत किया है, लेकिन आचार्य मम्मट ने इसका खंडन किया और कहा कि यदि मीमांसा शास्त्र इस उदाहरण में यह मानता है कि यहाँ पर अर्थापत्ति
से अर्थ का बोध होगा, न कि लक्षणा से, तो ऐसा ही जो वाक्य है वह गौर अनुबंधी इत्यादि है, तो वहाँ भी आप इस बात को स्वीकार कीजिए कि वहाँ पर जो है वह लक्षणा का उदाहरण नहीं है, अपितु वहाँ अविनाभाव संबंध के कारण वह बोध होता है। तर्हि अत्र वयम् एतत् विषयं ज्ञातवन्तः यत् कथम् आचार्येण मम्मटेन स्वस्य सिद्धान्तं प्रतिपादितं, अत्र अयं विषयः पूर्णः भवति। सम्प्रति अस्मिन् विषये वयं वस्तुतः पूर्वमेव ज्ञातवन्तः यत् गङ्गायां घोषः एतत् उदाहरणं कस्य वर्तते, लक्षणलक्षणायाः उदाहरणं वर्तते। अस्मिन् विषये तु चर्चा पूर्वमेव कृता, पुनरपि एकदा सूचयामि। गङ्गायां घोषः इत्यत्र तटस्य घोषाधिकरणत्वसिद्धये गङ्गाशब्दः स्वार्थम् अर्पयति। घोषादीनाम् अधिकरणत्वसिद्धिर्भवेत्, तदर्थं गङ्गाशब्दः स्वार्थम्, अभिधेयार्थं, संकेतितार्थं, मुख्यार्थम् अर्पयति, त्यजति। अतः अत्र परार्थं स्वसमर्पणम्, एतत् लक्षणं पठितं पूर्वं, तदनुसारम् अत्र लक्षणलक्षणा भवति, न तु उपादानलक्षणा। उपादानलक्षणाविषये स्वसिद्धये पराक्षेपः इति स्मर्तव्यम्, परार्थं स्वसमर्पणम् इति तु लक्षणलक्षणाविषये ज्ञातव्यम्। उभयरूपा चेयं शुद्धा उपचारेण अमिश्रितत्वात्, एतत् इदानीं स्पष्टं स्यात्। उभयरूपा च इयं शुद्धा, इयं लक्षणा उभयरूपा अर्थात् लक्षणलक्षणा उपादानलक्षणा च शुद्धा लक्षणा। शुद्धा लक्षणायाः द्वौ भेदौ उपचारेण अमिश्रितत्वात्। अत्र उपचारः नास्ति, सादृश्यसम्बन्धः नास्ति, तेन अमिश्रितत्वात्। अत एव अत्र गौणीलक्षणायाः विषयः न भवति, अपितु शुद्धालक्षणायाः विषयः भवति इति। तर्हि एतावत् पर्याप्तं वर्तते। इदानीम् आरम्भतः यत्र अस्माभिः लक्षणायाः लक्षणं पठितमासीत्, मुख्यार्थबाधे तद्योगे रूढितोऽथ प्रयोजनात्, ततः आरभ्य अत्र पर्यन्तं भवन्तः सम्यक्तया स्मरणं कृत्वा एतस्य अत्र ये गूढविषयाः सन्ति तेषां सम्यक्तया विश्लेषणं कृत्वा पठन्तु, स्मरन्तु। तदनन्तरम् इतोपि प्रश्नाः सन्ति, जिज्ञासा वर्तते चेत् पृच्छन्तु। तर्हि अद्य एतावदेव पाठयामि, इदानीं समापयामः। धन्यवादाः।